मे श्रोपंच मे द्रोणकलशांच मे वायव्यांच मे वृगांच मे पुरुषोड़कारांच मे स्वाकारांच मे अग्नि च मे धर्म च मे कर्म च मे सूर्य च मे प्राण च मे पृथ्वी च मे द्विति च मे द्युति च मे द्रोणकलशांच मे यज्ञेन कल्पतां साम च मे स्रोत च मे यजु च मे दीक्षा च मे रुदि च मे प्रति च मे यज्ञेन कल्पतां गर्भा च मे प्रत्यांच मे त्रिवस्यांच मे तुर्याटिं दज्यवाटं च मे दैत्यही च मे पंचविसंच मे पंचविसंच मे त्रिवस्यांच मे त्रियाण्य मे तुर्याटिं च मे तुर्यजं षष्ठवाच मे वश्यांच मे रुवज मे हेवंच मे यज्ञेन कल्पतां प्राणयज्ञेन कल्पतां वायव्यज्ञेन कल्पतां चक्षुयज्ञेन कल्पतां श्रोतयज्ञेन कल्पतां मनोयज्ञेन कल्पतां वाक्ययज्ञेन कल्पतां यज्ञयज्ञेन कल्पताम् एका च मे दश च मे पञ्च च मे सप्त च मे नव च मे एकादशी च मे त्रयोदशी च मे पञ्चदश च मे सप्तदश च मे एकविंशतिः च मे त्रयविंशतिः च मे चतुर्विंशतिः च मे नवविंशतिः च मे एकविंशतिः च मे त्रयविंशतिः च मे चतुर्विंशतिः च मे